येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं वाक्यकारं पतञ्जलिं मुनित्रयं नमस्कृत्य तदुक्तीश्वरी च वैयाकरणसिद्धान्तकौमुदी। इति सूत्रपर्यन्तं वयं दृष्टवन्तः। किं सूत्रमासीत्? नासिकोदरौष्ठ जङ्घा दन्त कर्ण शृङ्गाच्च इति सूत्रपर्यन्तम् अस्माकं चर्चा जाता। तदन्तर्गत कानिचन वार्तिकानि तस्मिन् विषये अपि चर्चा जाता। उच्छाच्च इति उदाहरणं तत्र कबरमहिषकरेभ्यो नित्यम् इति अभवत्। उपमानात् पक्षाच्च पुच्छाच्च इत्यपि अभवत्। तत्र एवमस्ति। तर्हि उपमानात् पक्षाच्च पुच्छाच्च इति पर्यन्तम् अस्माकं ह्यः चर्चा जाता। इदानीम् तस्य उदाहरणानि उलूकपक्षी शाला, उलूकपुच्छी सेना इति वयम् उदाहरणद्वयमपि चर्चितवन्तः। इदानीं तत्समाप्य वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति न क्रोडादि बहुवचः इति अग्रिमं सूत्रम्। न क्रोडादि बहुवचः इति सूत्रमस्ति। इदानीं एतं सूत्रं समाप्तम्। अग्रे यस् एतदस्ति न क्रोडादि बहुवचः इति सूत्रमस्ति। न क्रोडादि बहुवचः इति तत्र किमस्ति? न क्रोडादि बहुवचः इति तत्र द्विपदं सूत्रं। क्रोडा आदिः यस्य इति तत्र विग्रहवाक्यमस्ति। क्रोडा आदिः यस्य इति विग्रहवाक्यम्। तत्र एक पदद्वयं तत्र अस्ति। क्रोडा आदिः यस्य इति क्रोडादि, अनन्तरं बहुवचः इति द्वितीयः शब्दः। बहवः अचः यस्य इति तस्य विग्रहवाक्यम्। क्रोडा आदिः यस्य इति क्रोडादि, बहवः अचः यस्य विद्युत् समस्या आगता। अस्तु।
बहुवचः इति अस्ति। तर्हि तत्र अहं तदेव विग्रहवाक्यं वदन् आसम् तत्र किं किम् अस्ति इति उक्तं। बहवः अचः यस्य सः इति बहुवचः इत्यपि उक्तं। तत्र तथा चर्चा जाता। इदानीं पुनः किमस्ति तत्र एवमस्ति क्रोडादेः बहुवचश्च तत्र स्वाङ्गात् इति अनुवर्तते च इति अनुवर्तते। नीष् प्रत्यय विधायकं सूत्रमस्ति। नीष् प्रत्यय विधायकं सूत्रमस्ति। कल्याणक्रोडा इति उदाहरणमस्ति। तत्र पश्यतु क्रोडादि कश्चन गणः अस्ति। गणपठितशब्दाः ये सन्ति न क्रोडादि बहुवचः इति गणपाठं पश्यामः। तत्र एते केचन शब्दाः तत्र सन्ति। एकक्षणम् एतत् पश्यतु। क्रोडादिगणः अत्र अस्ति। क्रोडादिगणे एते शब्दाः सन्ति। क्रोडा, खुरा, ऊखा, बाला, शफा, गुदा, घोणा, नखा, मुखा, सुभगा, सुगला। एते शब्दाः क्रोडादिगणपठितशब्दाः। एते शब्दाः गणे भवन्ति। एते शब्दाः तत्र गणपठितशब्दाः भवन्ति। तत्र क्रोडा, खुरा, उखा, बाला, शफा, गुदा, घोणा, नखा, मुखा, सुभगा, सुगला इति। तर्हि एतेभ्यः क्रोडादेः बहुवचश्च यदा एकस्मिन् प्रातिपदिके बहवः अचः सन्ति तादृशप्रातिपदिकेभ्यः च बहुवचः च स्वाङ्गात् स्वाङ्गवाची शब्दात् नीष् निषेधः क्रियते। अत्र न नीष् इति अस्ति। नीष् निषेधः क्रियते। टाप् भवति। नीष् निषेधः क्रियते। नीष् निषेधः इति विषयः। तत्र एवमस्ति। तत्र पूर्वसूत्रेण यदा तत्र किं भवितुमर्हति तत्र नीष् प्रत्ययः भवितुमर्हति। तत्र स्वाङ्गाचोपसर्जनादिति तत्र सूत्रमस्ति। तेन सूत्रेण तत्र किं भवितुमर्हति नीष् प्रत्ययः भवितुमर्हति, परन्तु तस्य निषेधः अत्र क्रियते। नीष् निषेधः अनेन सूत्रेण क्रियते इति तस्य वैशिष्ट्यं। पश्यामः तत्र पश्यतु स्वाङ्गादिति नीष् प्राप्तः। स्वाङ्गाच्च इति सूत्रं वयं पठितवन्तः। स्वाङ्गाच्च संयोग उपसर्जना संयोगोपधादिति तत्र वयं सूत्रं पठितवन्तः। तेन सूत्रेण तत्र किं भवति स्वाङ्गाच्च उपसर्जनाद् संयोगोपधादिति सूत्रेण नीष् अत्र प्राप्नोति। तस्य निषेधः क्रियते अनेन सूत्रेण। इति विषयः। एकक्षणं ततः लैट् आयाति मम कष्टमस्ति। जस्ट् तर्हि स्वाङ्गाच्च उपसर्जनात् संयोगोपधादिति सूत्रेण अत्र किं भवति तत्र नीष् प्रत्ययः भवति। तस्य नीष् प्रत्ययस्य निषेधः अनेन सूत्रेण क्रियते। तदेव क्रोडाद्यन्तात् बहुवचन्तात् प्रातिपदिकात् तत्र किं भवति स्त्रियां नीष् प्रत्ययः न भवति इति अस्ति। तत्र एवमस्ति। तत्र पश्यामः वयं सूत्रार्थः स्पष्टः। नीष् निषेधः क्रियते अनेन सूत्रेण नीष् निषेधः क्रियते इति अस्ति। तर्हि तत्र पुनः तत्र अग्रे गच्छामः वयं तस्य उदाहरणं पश्यामः। एवमस्ति कल्याणक्रोडा इति अस्ति। क्रोडा इत्युक्ते अश्वानाम् उरः क्रोडा इति अस्ति। अश्वानाम् उरः क्रोडा इति तत्र विवरणे अपि दत्तमस्ति। अश्वानाम् उरः क्रोडा इति भुजान्तरवाची क्रोडशब्दः। द्वयोः भुजयोः मध्ये यः भागः भवति सः भागः उरः
इति वयं जानीमः। क्रोडा इति केवलम् अश्वानाम् उरः भवति। क्रोडा इति अश्वानाम् उरोभागः। तत्र स्वाङ्गवाची शब्दः, तत्र स्वाङ्गवाची शब्दः अस्ति। तत्र कल्याणक्रोडा इति अस्ति तस्य उदाहरणं। तत्र क्रोडा तस्य अश्वानामुरः कल्याणी क्रोडा यस्याः सा इति विग्रहवाक्यम्। अश्वविशेषणमस्ति। कल्याणी क्रोडा यस्याः सा, कल्याणी क्रोडा यस्याः सा इति तत्र विग्रहवाक्यम्। कल्याणी क्रोडा यस्याः सा इति विग्रहवाक्यम्। तत्र एवमस्ति बहुव्रीहिसमासः। कल्याणक्रोड इति शब्दः भवति। कल्याणक्रोडः कल्याणक्रोड इति प्रातिपदिकं भवति। कल्याणक्रोड इति प्रातिपदिकात् टापु प्रत्ययः भवति। ङीष् प्रत्ययः भवितुमर्हति, ङीष् प्रत्ययः भवितुमर्हति तत्र, परन्तु ङीष् प्रत्ययस्य तत्र निषेधः क्रियते। तर्हि कथं भवति? कल्याणक्रोडा इति भवति। कल्याणक्रोड इति प्रातिपदिकं, रैट्? कल्याणक्रोड इति प्रातिपदिकं, तस्मात् ङीष् भवितुमर्हति। तस्य ङीष् प्रत्ययस्य निषेधः क्रियते अत्र। तेन किं भवति? अत्र तत्र टाप् भवति। टाप् भवति चेत् आ भवति। तर्हि तत्र मिलित्वा कल्याणक्रोडा इति भवति। कल्याणक्रोडा इति तत्र शब्दः भवति। तत्र विशेषतया किमपि तत्र नास्ति। तर्हि प्रातिपदिकं कल्याणक्रोडा इति प्रातिपदिकं। कल्याणक्रोडा इति प्रातिपदिकात् आ इति टाप् प्रत्ययः। तर्हि किं भवति? तत्र सवर्णदीर्घे तत्र कल्याणक्रोडा इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये तस्य लोपे कल्याणक्रोडा इति शब्दः भवति। रैट्? इति एतस्य उदाहरणं। तत्र एकमस्ति। तदनन्तरं पुनः तत्र बहुवच् इत्यस्य उदाहरणमस्ति। सुजघना इति उदाहरणमस्ति। प्रातिपदिकमस्ति सुजघन इति। सुजघन इति प्रातिपदिकमस्ति। सुजघन इति प्रातिपदिकं। तत्र किमस्ति? एवमस्ति। तत्र शोभने जघने यस्याः सा इति अर्थः इति तत्र विग्रहवाक्यं। तत्र पश्यतु, जघनशब्दः जघन इति प्रातिपदिकमस्ति। बहुवच् अस्ति। तत्र अच् त्रयमस्ति। जकारोत्तरकारः, घकारोत्तरकारः, नकारोत्तरकारः इति तत्र स्वराः बहवः अचः अस्मिन् सन्ति इति बहुवच् इत्यस्य उदाहरणम् एतत्। अस्य विग्रहवाक्यमस्ति शोभने जघने यस्याः सा इति तस्य किमस्ति विग्रहवाक्यं। तस्मात् तत्र वस्तुतः सुजघने इत्यत्रापि किं भवितुमर्हति? तत्रापि एवमेवमस्ति। स्वाङ्गवाची शब्दः, तत्रापि ङीष् प्रत्ययः भवितुमर्हति। तस्य ङीष् प्रत्ययस्य अनेन सूत्रेण, न क्रोडादि बहुवचः इति सूत्रेण, अनेन सूत्रेण तत्रापि निषेधः क्रियते। निषेधः क्रियते चेत् तस्मात् पुनः टाप् प्रत्ययः भवति। अनुबन्धलोपे आ। तर्हि सवर्णदीर्घे किं भवति? सु ज क न इति भवति। सुजघना इति तत्र भवति। इति प्रातिपदिकं भवति। तस्मात् प्रातिपदिकात् सुप्रत्यये तस्य लोपे सुजघन इति भवति। इति प्रथम एकवचनं रूपं भवति। सुजघना इति प्रथम एकवचनं रूपं तत्र भवति। इति एतस्य विवरणमस्ति। तेन सह एतत् सूत्रम् अत्र समाप्यते। किं सूत्रम्? एतत् न क्रोडादि बहुवचः इति सूत्रम् अत्र समाप्तम्। अत्र एतत् सरलं सूत्रम्। तत्र बहु विवरणं किमपि तथा नास्ति।
अग्रे पश्यामः, अग्रे गच्छामः वयं। तत्र अग्रिमं सूत्रमस्ति सह नञ् विद्यमानपूर्वाच्च इति अस्ति। सह नञ् विद्यमानपूर्वाच्च इति सूत्रम्। तत्र एवमस्ति सह नञ् विद्यमानपूर्वाच्च इति, अर्थात् तत्र त्रयः शब्दाः सन्ति। सह इति, नञ् इति, विद्यमान इति। एतत् पूर्वं भवति चेत् स्वाङ्गवाची शब्दः। सह पूर्वात्, नञ् पूर्वात्, विद्यमानपूर्वात् इति अस्ति। विद्यमानपूर्वात् इति अस्ति। तर्हि स्व अङ्गात् च उपसर्जनात् असंयोगोपधात् न ङीष् एतावत् अनुवर्तते। अत्रापि ङीष् निषेधः क्रियते। अत्रापि सह इत्यादि त्रिकपूर्वात् न ङीष् इति अत्रापि निषेधसूत्रमस्ति। एतद् विधिनिषेधः क्रियते। विधिनिषेधः अस्ति अत्रापि, विधिनिषेधः क्रियते अत्रापि। तत्र पश्यतु कस्य निषेधः क्रियते? ङीष् प्रत्ययस्य निषेधः क्रियते। तत्र काशिकायां पश्यामः स्वाङ्गात् च उपसर्जनात् इति नासिकादरौष्ठजङ्घादन्तकर्णशूर इति च प्राप्तः ङीष् प्रतिषिध्यते इति अस्ति। तत्र सूत्रद्वयेन तत्र किं भवितुमर्हति? ङीष् प्रत्ययः भवितुमर्हति। स्वाङ्गाच्च उपसर्जनात् असंयोगोपधात् इति सूत्रेणापि ङीष् भवितुमर्हति। नासिकोदर औष्ठजङ्घादन्तकर्णः इत्यनेनापि तत्र एतद् भवितुमर्हति। तर्हि एतयोः द्वयोः ङीष् अनेन सूत्रेण प्रतिषिध्यते इति एतस्य आशयः, सूत्रस्य वृत्तिः। तदेव तत्र दत्तं सह नञ् विद्यमान एवं पूर्वात् प्रातिपदिकात् स्त्रियां तत्र ङीष् प्रत्ययः न भवति इति सूत्रस्य अर्थः। स्वाङ्गाच्च उपसर्जनात् तथा नासिकोदरोष्ठ इति सूत्रद्वयेन प्राप्त ङीष् विकल्पस्य अनेन सूत्रेण बाधा क्रियते इति आशयः। अनेन सूत्रेण अत्र बाधा अस्ति, निषेधः भवति। निषेधः भवति तत्र सह इति विद्यमानाः इति भवति। तत्र सह इति शब्दः अपि अस्ति, विद्यमान शब्दः अपि अस्ति। विद्यमाननासिका इति सह इत्यस्यापि विद्यमान इत्येव अर्थः भवति, परन्तु शब्दः भिन्नः। सह इत्यस्य अर्थः अपि विद्यमानः इत्येव सह शब्दस्य अर्थः। तर्हि अत्र तु एवमस्ति, सह अनन्तरं नञ् अनन्तरं पुनः किमस्ति? विद्यमान इति। एतेषां त्रयाणां योगे एवं भवति। यदा तत्र उदाहरणं पश्यामः, सकेशा इति उदाहरणमस्ति। सकेशा इति, सकेशा इत्युक्ते सह इत्युक्ते विद्यमानाः इत्यर्थः। सह इत्युक्ते विद्यमानाः केशाः यस्याः सा, विद्यमानाः केशाः यस्याः सा इति विग्रहवाक्यं भवति। सः इत्यस्य विद्यमानाः केशाः यस्याः सा इति विग्रहवाक्यं तत्र अस्ति। तस्मिन् विग्रहवाक्ये सति तत्र एवमस्ति, सह शब्दस्य स आदेशः भवति। भवन्तः जानन्ति यदा समासे सह शब्दस्य किं भवति? तत्र एवमस्ति खलु, उपसर्जनस्य इति सूत्रमस्ति। समासे उपसर्जनस्य इति सूत्रं भवति। तेन सूत्रेण तत्र किं भवति? सह इत्यस्य स्थाने तत्र सह इत्यस्य स्थाने स आदेशः भवति। तेन सकेशा इति भवति, सह केशा इति न भवति। कारणं सह इत्यस्य स्थाने
स इति आदेशः भवति। तस्मात् इति तत्र एवं भवति। तर्हि सः केशैः वर्तते इति वा अथवा सः विद्यमानाः केशाः यस्याः इति भवति वा, तर्हि एनिवे तथा विग्रहवाक्यं तु द्विधा तत्र वक्तुं शक्यते। एकैकस्मिन् ग्रन्थे एकैकप्रकारेण तस्य विग्रहवाक्यस्य कथनमस्ति। अस्तु, तत्र तत्र एवमस्ति वोपसर्जनस्य इति। अनन्तरं तत्र स्वाङ्गाच्च इति सूत्रेण तत्र किं भवितुमर्हति, तत्र विकल्पे ङीष् प्रत्ययः भवितुमर्हति। साङ्गाच्च उपसर्जनात् असंयोगोपथादिति तत्र किं भवितुमर्हति, ङीष् प्रत्ययः भवितुमर्हति। तस्य निषेधः क्रियते अत्र, तेन सकेशा इति तत्र रूपं भवति। सकेशा इति तत्र रूपं भवति। तस्य प्रक्रिया तु करणीया इति नास्ति, तथापि एकवारं दर्शयामि। केवलं समान प्रक्रिया अस्ति। अहम् उक्तवान्, विग्रहवाक्यम् उक्तवान्, तस्य कथं समासः भवति इत्यपि उक्तवान्। तर्हि सकेश इति शब्दः प्रातिपदिकं भवति। सकेश प्रातिपदिकात् ङीष् भवितुमर्हति, परन्तु तथा तस्य निषेधः भवति अनेन सूत्रेण। अत्र ङीष् निषिध्यते। तेन कारणेन तत्र किं भवति, टाप् प्रत्ययः भवति, अकारान्त शब्दः अजाद्यदष्टाप् इति। तर्हि तत्र किं भवति, सकेशा इति भवति। सकेशा इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययस्य लोपे तत्र सकेशा इति तत्र प्रथमा एकवचनं रूपं भवति। एवं प्रथमा एकवचनं रूपं भवति। रैट्, सकेशा इति अस्ति। तदनन्तरं पुनः द्वितीयम् उदाहरणं तत्र किमस्ति, अकेशा इति अस्ति। अकेशा, सकेशा इव अकेशा अपि भवति। तत्र अकेशा इत्युक्ते किमस्ति, अकेशा इत्यस्य किं भवति, अकेशा अविद्यमानाः केशाः यस्याः सा। अविद्यमानाः केशाः यस्याः सा इति तत्र किं भवति, तत्र वस्तुतः किं, तत्रापि समासविषयः अस्ति। समासः किमस्ति, तत्र अविद्यमानाः केशाः इति अस्ति खलु विग्रहवाक्यं। कथमस्ति, भवतां पुस्तके अस्ति वा, बालमनोरमायां न दृश्यते। अविद्यमानाः इति भवति खलु। अविद्यमानाः केशाः यस्याः सा इति भवति विग्रहवाक्यं। यस्याः सा इति विग्रहवाक्यं भवति। तर्हि अत्र किं भवति, समासः भवति। समासः भवति चेत् समासः भवति चेत् तत्र किं भवति, अविद्यमाना इत्यस्य स्थाने तत्र किं भवति, नञो अस्त्यर्थानाम् इति सूत्रेण तत्र किं भवति, विद्यमान इत्यस्य लोपः भवति बहुव्रीहिसमासे। अविद्यमानाः केशाः इति बहुव्रीहिसमासः। तत्र किं भवति, तत्र समासः भवति। समासः भूत्वा तत्र विद्यमानशब्दस्य लोपः भवति। केन वार्तिकमस्ति, तत्र नञो अस्त्यर्थानाम् इति वार्तिकमस्ति। नञो अस्त्यर्थानाम् इति वार्तिकेन तत्र किं भवति, विद्यमानशब्दस्य लोपः भवति। तर्हि किम् अवशिष्यते, अ इत्येव अवशिष्यते। अ पुनः केश इति, अकेश इति प्रातिपदिकं भवति। अकेश इति प्रातिपदिकं भवति चेत् तत्र किं भवति, तत्र किं भवति, तत्र अकेश इति टाप् भवति। पुनः टाप् इति आ भवति, सवर्णदीर्घः भवति। तर्हि अकेशा इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये तत्र पुनः तस्य लोपे अकेशा इति अत्र अकेशा इति प्रथमा एकवचनं रूपं भवति। तत्र अकेशा इति तदभूत्। तदनन्तरं पुनः तृतीयम् उदाहरणमस्ति, विद्यमाननासिका इति तृतीयम् उदाहरणं। विद्यमाननासिका इति अस्ति। विद्यमाननासिका इत्युक्ते किमस्ति,
यदा किमस्ति तत्र विद्यमाना नासिका यस्याः विद्यमाना नासिका यस्याः सा इति विद्यमान नासिका इति एकः प्रयोगः। इदानीं किं वदामः वयं सर्वेषां तु नासिका तु अस्ति एव, तर्हि विशेषतया एतस्य किमिति न जानामि। विद्यमान नासिका इति कुत्रचित् प्रयोगः भवति। विद्यमान नासिका इति प्रयोगः। तर्हि नासिका इति नासिका इति भवति। तत्र विग्रहवाक्यमस्ति विद्यमाना नासिका यस्याः सा इति तत्र विग्रहवाक्यं। तत्र नासिकोदरोष्ठ इति सूत्रेण प्राप्तस्य नीष् प्रत्ययस्य अत्र प्रतिषेधः क्रियते। नासिकोदरोष्ठ इति पूर्वसूत्रम् अस्माभिः दृष्टं, तेन सूत्रेण तत्र प्राप्तस्य नीष् निषेधः क्रियते। पूर्व उदाहरणद्वयं स्वाङ्गाच्च इति सूत्रेण प्राप्तस्य नीषः निषेधः क्रियते। अस्मिन् उदाहरणे नासिकोदरोष्ठ इति सूत्रेण प्राप्तस्य नीष् प्रत्ययस्य निषेधः क्रियते इति एतस्य वैशिष्ट्यम्। एतावदेव तस्मिन् विषये वक्तव्यमस्ति। एकक्षणम्। अहम् अस्मिन् सन्दर्भे किमपि वदामि इति उक्तवान् आसम्, तदेव अहम् अन्विष्यन् अस्मि। किम् उक्तवान् आसम्? बाध्यबाधकभावः वा? मध्ये अपवादाः उत्तरान् विधीन् तदुक्तवान्। मध्ये अपवादाः तदेव अस्ति वा? तत्परिभाषा विषयम् उक्तवान् आसम् वा? गतसूत्रे एव अस्ति। अभवत् वा? तदुक्तम् अस्ति न मया? एवम् एवम् एवम्। मध्ये अपवादाः उत्तरान् विधीन् बाधन्ते इति किमपि अस्ति खलु? तदुक्तवान्। मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न उत्तरान् इति परिभाषा अस्ति। रैट् रैट् रैट्। नासिकोदरोष्ठ इत्यत्रैव। आम् आम्। तत्र एवम् अस्ति खलु, तत्र एकः विषयः अस्ति। तत्र नासिकोदरोष्ठ इत्यादि नीष् विकल्पः तुङ्गनासिकी इत्यादि तत्र चरितार्थः अस्ति। किमस्ति? तत्र नासिकोदरोष्ठ इति तत्र सूत्रमस्ति, तस्य चरितार्थता अर्थात् तस्य प्रयोजनं, तस्य चरितार्थता कुत्र भवति? तत्र भवति तुङ्गनासिकी इत्यादि उदाहरणेषु। पुनः सहनञ् विद्यमान इति इदं सूत्रं, सहनञ् विद्यमाना च इति सूत्रं सहकेशा इत्यादिषु चरितार्थम् अस्ति। सहकेशा इत्यादिषु एतदस्ति। परन्तु सहनासिका इति प्रयोगः भवति। सहनासिका इत्यादि तत्र उभयदापि अर्थात् एकस्मिन्नेव समये तत्र सूत्रद्वयस्यापि तत्र किं भवति? प्रवृत्तिः भवति। सहनासिका इति उदाहरणं। सहनासिका इति उदाहरणे किं भवितुमर्हति? तत्र सूत्रद्वयस्य प्रवृत्तिः एकदा भवति। किं किं? सहनञ् विद्यमान इति सूत्रस्यापि प्रवृत्तिः अस्ति, तत्र नासिकोदरोष्ठ इति सूत्रस्यापि प्रवृत्तिः भवति। रैट्? कारण नासिका शब्दः अस्ति इति कृत्वा नासिकोदर इति सूत्रस्य प्रवृत्तिः भवति। तदनन्तरं पुनः सहनञ् विद्यमान इति सूत्रेण तस्यापि प्रवृत्तिः भवति। तर्हि तत्र कस्य सूत्रस्य प्रवृत्तिः तत्र भवति इति प्रश्नः अस्ति। रैट्? तत्र तस्य उत्तरमस्ति। तत्र किमस्ति? सहनञ् विद्यमान पूर्वाच्च इति सूत्रमस्ति। तत् सूत्रं नासिकोदर इति सूत्रात् परवर्ती अस्ति।
परवर्ती अस्ति इति कृत्वा तत्र किं भवति पूर्ववर्ती नासिकोदर इति सूत्रस्य तस्य बाधा भवति तेन इति राइट केन सूत्रेण कस्य बाधा भवति सहनं विद्यमान पूर्वाच्च इति सूत्रं परसूत्रम् अस्ति इति कृत्वा नासिकोदर इति सूत्रस्य बाधा भवति तेन सूत्रेण तेन कारणेन सहनासिका इत्यत्र नीष् निषेधः भवति इति तस्य उत्तरं तदेव अहं किञ्चित् वदामि इति उक्तवान् आसम् पूर्वमेव यदा सूत्रं यदा भवति तदा वदामि इति अहम् उक्तवान् आसम् मध्ये अपवादविषयः मया प्रतिपादितः इति मन्ये मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न उत्तरान् इति तदहम् उक्तवान् तर्हि अत्र एकः विप्रतिषेधविषयः अत्र अस्ति तत् विप्रतिषेधविषयः कथनीयः आसीत् अस्तु नाम तावत् पर्याप्तम् अनन्तरं तु कालान्तरे अवगम्यते अग्रे गच्छामः वयम् इदानीम् अग्रिमं सूत्रमस्ति अस्माकं किं सूत्रमस्ति अत्र पश्यामः अग्रे सहनं विद्यमान पूर्वाच्च इति सूत्रम् अत्र समाप्तं नखमुखात् संज्ञायाम् इति सूत्रं नखमुखात् संज्ञायाम् इति अग्रिमं सूत्रं नखमुखात् संज्ञायाम् तत्र किमस्ति नखमुखात् संज्ञायाम् इत्यत्र नखमुखात् संज्ञायाम् इति द्विपदं सूत्रं नखमुखात् इति समाहारद्वन्द्वः नखं च मुखं च नखमुखम् इति समाहारद्वन्द्वः तस्मादित्यर्थे नखमुखात् इति पञ्चमी एकवचनं संज्ञायाम् इति कस्याश्चित् नाम भवति संज्ञा भवति नाम भवति तथा यदि नामरूपेण कस्यापि भवति प्रयोगः तर्हि तत्र एवं भवति तर्हि नखमुखात् संज्ञायाम् अनुवृत्ति पूर्व अनुवृत्ति अस्ति स्वाङ्गाद् च अनन्तरम् उपसर्जनात् असंयोगोपथात् न ङीष् इति एतावत् अत्र अनुवृत्ति अस्ति तत्र किं भवति नखमुखात् संज्ञायाम् इति अस्ति अत्र ङीष् निषेधः क्रियते यथा पूर्वं ङीष् निषेधः क्रियते निमित्तं किमस्ति कुत्र ङीष् निषेधः क्रियते नखशब्दः अनन्तरं मुखशब्दः नखरूप स्वाङ्गवाचकान्त शब्दः अनन्तरं मुखरूप स्वाङ्गवाचकान्त प्रातिपदिकम् इति प्रातिपदिकद्वयं किम् अस्ति नखरूप स्वाङ्गवाचकान्त प्रातिपदिकं मुखरूप स्वाङ्गवाचक प्रातिपदिका इति द्वयं तर्हि एताभ्यां किं भवति प्रातिपदिकाभ्यां ङीष् निषेधः क्रियते तत्र पश्यतु काशिकायां सूत्रार्थं पश्यामः नख मुखान्तात् प्रातिपदिकात् संज्ञायां विषये स्त्रियां ङीष् प्रत्ययः न भवति इति अस्ति ङीष् प्रत्ययः न भवति ङीष् प्रत्ययस्य निषेधः क्रियते तत्र एवमस्ति तर्हि तत्र स्वाङ्गाच्च उपसर्जनात् इति सूत्रेण ङीष् प्राप्तस्य ङीषः अनेन सूत्रेण बाधा क्रियते प्रतिषेधः क्रियते इति अर्थः यत्र यत्र प्रतिषेधः भवति तत्र विधिसूत्रं तु वक्तव्यमेव भवति तत्र विधिसूत्रस्य अन्यथा विधि नास्ति चेत् कुत्र निषेधः क्रियते कस्य निषेधः क्रियते कोऽपि न आगच्छति चेत् मा आगच्छतु इति किमर्थं वक्तव्यं तत्र नखमुखान्तात् प्रातिपदिकात् संज्ञायां विषये स्त्रियां ङीष् प्रत्ययः भवति अत्र स्वाङ्गाच्च उपसर्जनात् असंयोगोपधात् इति सूत्रेण तत्र किं भवितुमर्हति प्राप्तस्य ङीष् प्रत्ययस्य अनेन सूत्रेण तत्र प्रतिषेधः क्रियते इति तत्र टाप् प्रत्ययः भवति तादृशेभ्यः शब्देभ्यः उदाहरणाय शूर्पणखा इति शब्दः वज्रनखा गौरमुखा कालमुखा इत्यादि शब्दाः तत्र काशिकायां तत्र दत्ताः सन्ति तत्र वयं पश्यामः सिद्धान्तकौमुद्याम् अस्ति
तत्र काशिकाकारः कालमुखः इति उक्तवान्, तर्हि सिद्धान्तकौमुदीकारः गौरमुखः इति उक्तवान्। अस्तु नाम पश्यतु, शूर्पणखा इति अस्ति। शूर्पणखा इति नाम अस्ति तस्याः, तस्याः रावणभगिन्याः नाम अस्ति शूर्पणखा। तस्य किमस्ति? शूर्प इव नखाः, शूर्प इव नखाः, शूर्प इव नखाः एकवचनं, शूर्प इव नखाः यस्याः सा। शूर्पः इत्युक्ते, शूर्पः इति किमस्ति? शूर्पः इति भवन्तः किं वदन्ति? यदा भवतां गृहे तण्डुलादिकं यदा शुद्धं कर्तुं तदुपयुज्यते न, एक सूप् इति वदति, किं वदति तस्य? सूपः, सूप्, सूप् इति तदेव किं वदति? यदा मराठी भाषायां तथा वदति, हिन्दी भाषायां सूप् एव, मलयाळ भाषायां मुरम् इत्युच्यते तस्य। अस्तु, तत्र सिद्धान्तकौमुदी ङीष् न स्यात् इति अस्ति, ङीष् न स्यात् इति अस्ति। तत्र एवमस्ति। तर्हि शूर्प इव नखाः, तर्हि तस्याः नखाः शूर्पाकाराः, तादृशबृहदाकाराः। तर्हि तर्हि शूर्पणखा इति तस्य शूर्प नखा यस्याः इति तत्र नत्वं भवति। किं भवति? शूर्पनख इति अस्ति खलु, तत्र शूर्पनख इति भवति। कथमस्ति? शूर्प नख इति शब्दः भवति मूलतः, परन्तु तत्र नकारस्य किं भवति? नकारादेशः भवति। पूर्वपदात् संज्ञायाम् अगः इति एकं सूत्रमस्ति। पूर्वपदात् संज्ञायाम् अगः इति सूत्रेण तत्र नकारस्य नकारादेशः भवति। तर्हि शूर्प नख शूर्पण शूर्पणखा इति शूर्पणख इति प्रातिपदिकं भवति। शूर्पणख इति प्रातिपदिका तत्र स्वाङ्गाच्चोपसर्जनाद संयोगो वधात् इति सूत्रेण तत्र ङीष् भवितुम् अर्हति, परन्तु तस्य निषेधः अनेन सूत्रेण। तर्हि टापु प्रत्ययः भवति। तर्हि सवर्णदीर्घे तत्र किं भवति? शूर्पणखा इति भवति, शूर्पणखा भवति। तस्मात् सुप्रत्ययः, सुप्रत्यये सति तत्र तस्य लोपे शूर्पणखा इति शूर्पणखा इति भवति। एवं गौरमुखा अपि एवमेवम् अस्ति। अपरम् उदाहरणमस्ति गौरम्। गौरं मुखं यस्याः सा, गौरं मुखं यस्याः सा इति गौरमुखा इति अस्ति। गौरमुखा इति तत्रापि गौरमुखा इति रूपं भवति। गौरमुखा इति तत्रापि किमपि नास्ति, आ भवति गौरमुखा इति समानम्। तर्हि एतद्वयं तस्य उदाहरणानि। गौरमुखा अनन्तरं तत्र शूर्पणखा इति एतद्वयमपि नाम अस्ति, नाम अस्ति, विशेषणं नास्ति, विशेषणं नास्ति, नाम अस्ति, संज्ञा अस्ति। यदि संज्ञायाम् इति तेन कारणेन तत्र उक्तम्। यदि संज्ञायाम् इति तस्य प्रयोजनं किमस्ति? कुत्रचित् विशेषणरूपेण आगच्छति तर्हि तत्र अस्य प्रयोगः एवं न भवति। तदा ताम्रमुखी कन्या, ताम्रमुखी कन्या इति तत्र अस्ति। ताम्रमुखी इत्यस्य तत्र कः अर्थः? ताम्रमुखी, ताम्रवर्णयुक्त मुखं यस्याः अस्ति, ताम्रमुखी इति अस्ति। तत्र संज्ञा नास्ति। ताम्रं मुखं, ताम्रवर्णः, ताम्रं मुखं यस्याः सा इति अस्ति, परन्तु तत्र किमस्ति? नाम अस्ति, तस्य नाम नास्ति, विशेषणमस्ति। ताम्रमुखी कन्या, ताम्रमुखी कन्या, या कापि कन्या भवति, तत्र संज्ञा नास्ति, तस्याः नाम नास्ति। तस्मात् तत्र ङीष् निषेधः न भवति। तत्र तु संज्ञायाम् इति प्रयोगेण, सूत्रे संज्ञायाम् इति प्रयोगेण तत्र किं प्रयोजनं? यत्र संज्ञार्थः नास्ति, विशेषणरूपेण भवति, तत्र तु किं नास्ति?
तत्र अयं प्रतिषेधः न तत्र स्वाङ्गाच्च उपसर्ज असंयोगो स्वाङ्गाच्च उपसर्जनात् संयोगो भवति सूत्रेण तत्र नीष् प्रत्ययः भवति नीष् प्रत्ययः भवति चेत् तत्र ताम्रमुखी इत्येव रूपं भवति नीष् प्रत्ययान्त शब्दः भवति ताम्रमुखी इति भवति कारणं तत्र संज्ञा नास्ति इति कृत्वा तत्र ताम्रमुखी इति भवति ताम्रमुखी इति प्रातिपदिकं तस्मात् प्रथमा एकवचने ताम्रमुखी इति तदुदाहरणमस्ति ताम्रमुखी इति अस्ति ताम्रमुखी तदनन्तरं तदभवत् तर्हि एतस्य सूत्रस्य विवरणं सामान्यतः अत्र समाप्तं तर्हि शूर्पणखा गौरमुखा इत्यादि स्थानेषु विशेषः नाम तत्र संज्ञा अस्ति अत्र ताम्रमुखी इत्यत्र संज्ञा नास्ति इति कृत्वा तत्र नीष् निषेधः न भवति इति एतस्य सूत्रस्य आशयः तर्हि नीष् निषेध विधायकम् एतत् तृतीयं सूत्रं न कृणादि बहुवचः अभवत् सहनं विद्यमान पूर्वाच्च इति अभवत् नखमुखात् संज्ञायाम् इत्यपि अभवत् इदानीं सूत्रत्रयं क्रमशः नीष् निषेधः क्रियते राइट अग्रिमं सूत्रमपि नीष् निषेधः क्रियते अग्रिमं सूत्रं एतत् सूत्रं समाप्तम् इदानीं नखमुखात् संज्ञायाम् इति सूत्रम् एतत् सर्वं प्रतिपादितं राइट अग्रे गच्छामः दिक् पूर्वपदात् नीत् इति अग्रिमं सूत्रम् दिक् पूर्वपदात् दिक्वाचक शब्दः यदि पूर्वपदं भवति दिक् पूर्वपदात् अन्य सर्वम् अनुवृत्ति अस्ति स्वाङ्गान्तात् प्रातिपदिकात् परस्य नीशः तत्र निषेधः नास्ति अत्र नीशः स्थाने नीप् आदेशः क्रियते अत्र नीशः नीप् आदेशः इति किञ्चित् विचित्रनियमः अत्र अस्ति नीशः नीप् आदेशः क्रियते इति अस्ति तत्र दिक् पूर्वपदात् दिक्वाजी शब्दः अत्र पश्यतु केवलं स्वरभेदः भवति तावदेव स्वरभेदः भवति नीशः स्थाने नीप् करोति चेत् तत्र किं भवति स्वरभेदः भवति तावदेव परन्तु षित् भवति एतत्तु पित् भवति षित् पित् इति भेदः भवति अन्यत् किमपि नास्ति तत्र कारणं स एव लाभः अस्ति यदा तत्र अनुदात्त सुप्पितौ इति सूत्रेण इ इति अनुदात्तः भवति नीप् करोति चेत् अनुदात्तः भवति कारणम् अनुदात्तौ सुप्पितौ इति तत्र स्वरविधायकसूत्रमस्ति किं सूत्रम् अनुदात्तौ सुप्पितौ पित् भवति चेत् तत्र इ इति अनुदात्तः भवति तर्हि प्राङ्मुखी इति भवति चेत् तत्र किं भवति प्रामुखी इति नीषु भवतु नीप् भवतु प्रामुखी इत्येव रूपं भवति रूपे भेदः नास्ति परन्तु अत्र केवलम् एकः एव भेदः अस्ति तत्र नीष् प्रत्ययः भवति चेत् वदामि एतत् प्रथमं सूत्रं पश्यामः अरे सूत्रं का संख्या अस्ति एकक्षणं दिक्पूर्वपदात् इति अस्ति तत्र पूर्वपदात् इति अस्ति तत्र पश्यतु नीष् इति अनुवर्तते अनुपसर्जनात् इति अनुवर्तते वयं सूत्रं पश्यामः स्वाङ्गात् च उपसर्जनात् इत्येवम् आदिविधि प्रतिषेध विषयः सर्वेपि
अपेक्षन्ते सर्वोपि अपेक्षते तत्पूर्वमुक्तं स्वाङ्गात् इति भवति उपसर्गे सर्वम् अत्र भवति यदा पूर्वं यत्र नीष् विहितं तत्र तदपवादः इति यत्र नीष् प्रत्ययः विधीयते साचोपसर्जनादसङ्गोपधातु वा तेन सूत्रेण यद् विधीयते तस्य निषेधः अनेन सूत्रेण अतः एतेन सूत्रेण दिक्पूर्वपदात् प्रातिपदिकात् नीप् प्रत्ययः भवति इति केवलं स्वरे विशेषः इति अस्ति अत्र दत्तमस्ति स्वरे विशेषः इति तत्र उक्तमस्ति केवलं स्वर विषयकभेदः भवति अन्यत् किमपि तत्र कोऽपि विशेषः अत्र नास्ति सिद्धान्तकौमुद्यां पश्यामः दिक्पू स्वाङ्गात् इति अस्ति दिक् पूर्वपदं यस्य इति विग्रहः दिक् पूर्वपद शब्दस्य विग्रहवाक्यमस्ति दिक् पूर्वपदं यस्य इति स्वाङ्गादित्य अनुवर्तते इति अन्यतो ङीष् इत्यतः ङीष् इत्यनुवृत्तं तत्र ङीषः इति षष्ठी अनुवर्तते तत्र वस्तुतः एकः प्रश्न आचार्यः ङीषः स्थाने ङीप् किमर्थं विधानं करोति इति प्रश्नः साक्षात् ङीप् एव विधानं कर्तुं शक्नोति न ङीषः स्थाने ङीप् विधानमर्थं करोति यदि अस्य दिक्पूर्वपदात् ङीप् इत्येव कृत्वा न ङीषः स्थाने इति किमर्थं वक्तव्यम् इति एकः प्रश्नः अस्ति तत्र दूरमायाम् अस्ति भवन्तः पश्यन्तु स्वतन्त्रो ङीपेव विधीयताम् इति न च वाच्यं तथा न वक्तव्यम् किमर्थं न तथा सति प्रागुल्फ इत्यादवपि असंयोगोपदं निषेधं बाधित्वा तत्र ङीप् प्रसङ्गात् इति अन्येषु कुत्रचित् स्थानेषु अपि तत्र भवितुमर्हति ङीषः ङीपादेशविधौ तु स्वाङ्गाचोपसर्जनात् असंयोगादिति विहित ङीषः ङीपिदानात् न दोषः अन्यथा अन्यत्रापि तस्य किं भवति लक्षणस्य तस्य अतिव्याप्तिः भवति अतिव्याप्तिः भवितुम् अर्हति अतिव्याप्तिदोषः भवति यदि साक्षात् ङीप् करोति चेत् प्रागुल्फ इत्यादावपि तत्र किं भवति असंयोगोपधादिति निषेधमस्ति तत्र तद् बाधित्वा तत्र किं भवति ङीप् प्रसङ्गः भवति कारणं तत्र असंयोगोपधादिति स्वाङ्गाचोपसर्जनात् असंयोगोपधादिति तत्र उपधा भवति चेत् प्रागुल्फ इति अस्ति खलु तत्र तर्हि तत्रापि किं भवति दिक्पूर्वपदमस्ति इति कृत्वा तत्र किं भवति साक्षात् ङीप् प्रत्ययः भवति ङीप् प्रत्ययः भवति प्रागुल्फा इति रूपं न भवति प्रागुल्फी इति भवितुमर्हति तत्र अन्यत्र अतिव्याप्तिः भवति अर्थात् यदा अतिव्याप्तिदोषः तत्र भवितुमर्हति तत्र तेन कारणेन आचार्यः ङीष् विधानस्य यत्र ङीष् प्रत्ययः प्राप्तः तस्य निषेधः अत्र आदेशः क्रियते अत्र ङीपः आदेशः क्रियते इति तत्र विषयः अस्ति इदानीं भवन्तः ज्ञातवन्तः स्युः इदानीम् अन्यतो ङीष् इति सूत्रेण प्राप्तस्य ङीष् इति ततः अनुवृत्तिः अस्ति अत्र स्वाङ्गात् प्रातिपदिकात् इत्यपि अत्र अनुवृत्तिः अस्ति तस्मात् पुनः तस्मात् इत्युत्तरस्य इति परिभाषा तत्र एवम् इदानीम् एतावत्पर्यन्तम् अनन्तरम् एतदहम् उक्तवान् वयं पश्यामः तस्य उदाहरणं पश्यतु प्राङ्मुखी इति उदाहरणमस्ति प्राङ्मुखी इति उदाहरणमस्ति प्राङ्मुखी इत्युक्ते तस्य प्राक् मुखं यस्याः सा प्राक् मुखं यस्याः सा इति विग्रहवाक्यम् प्राक् मुखं यस्याः सा प्राक् मुखं यस्याः सा इति तत्र विग्रहवाक्यं तस्मात् किं भवति ककारस्य ङकारादेशः भवति तेन तत्र प्राङ् इति भवति तत्र प्राङ्मुख इति भवति रैट्
प्राङ्मुख इति भवति। प्राङ्मुख इत्यत्र वस्तुतः प्राक् इति अस्ति खलु, प्राङ्मुख इति प्रातिपदिकं। प्राङ्मुख प्राक्मुख इति अस्ति ककारस्य, तत्र किं भवति, परसवर्णः भवति। परसवर्णः भूत्वा तत्र प्राङ्मुख इति भवति, ङकारादेशः भवति। ङकारादेशः भवति प्राङ्मुख इति भवति। प्राक् इति निपातः अस्ति, प्राक् इति निपातः अस्ति। निपाताः आद्युदात्ताः इति नियमः अस्ति। निपाताः आद्युदात्ताः इति नियमः अस्ति। तत्र आद्युदात्तः भवति, आद्युदात्तः। अनन्तरं बहुव्रीहौ सः शब्दः, बहुव्रीहिसमये सः शब्दः कीदृशः भवति, पूर्वपदम् अस्ति। अर्थात् प्राङ्मुख इति शब्दः निपातः अस्ति, आद्युदात्तः। बहुव्रीहिसमासे सः शब्दः पूर्वपदम् अस्ति, प्राक् इति पूर्वपदम्। तर्हि बहुव्रीहौ प्रकृत्या पूर्वपदम् इति, प्रकृत्या उपपद, तत्र उदात्तत्वं तु तिष्ठत्येव। तत्र सूत्रमस्ति बहुव्रीहौ, वस्तुतः एतत् सर्वं स्वरप्रकरणे अस्ति। स्वरप्रकरणं पठनीयं भवति, वैदिक स्वरप्रक्रिया इत्यत्र एतानि सूत्राणि भवन्ति, तत्र पठनीयमस्ति। केवलम् अहम् उपरि वदामि तावदेव, कारणम् इदानीं पूर्णसूत्राणि स्वीकृत्य अत्र विवरणं न शक्यते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इति अस्ति। तेन सूत्रेण तत्र किं भवति, पूर्वपदस्य उदात्तत्वम् अस्ति। यदा ङीष् यदा करोति, ङीष् प्रत्ययः यदा करोति, तत्र किं भवति, ङीष् प्रत्यये स्वरः भवति। यदा षित् अस्ति खलु, शकारः इत् अस्ति इति, तत्र किं भवति, तत्र अन्तोदात्तत्वं भवति। ङीष् प्रत्ययः यदि भवति, तत्र स्वरस्य उदात्तत्वेन, तेन कारणेन अन्तोदात्तत्वं भवति, अन्तोदात्तत्वं भवति। अनुदात्तं पदमेकवर्जम् इति तत्र नियमः अस्ति। अनुदात्तं पदमेकवर्जम् इति नियमेन अन्य सर्वम् अनुदात्तं भवति, अनुदात्तं भवति। किं जातम्? कश्चन अन्म्यूट् अभवत् मध्ये एव। अस्तु, तर्हि अस्तु नाम, तत्र अनुदात्तौ सुप्पितौ इति एकं सूत्रम्। अनुदात्तौ सुप्पितौ इति सूत्रेण इ इत्यस्य अनुदात्तः भवति। तेन कारणेन प्राङ्मुखी इति शब्दः आद्युदात्तः एव भवति इति इदानीं भवतः अधिकं न ज्ञातवन्तः, अहमपि जानामि। किमर्थम् इत्युक्ते एते सर्वे नियमाः स्वरप्रक्रियाविषये निर्दिष्टाः नियमाः सन्ति। तेन कारणेन एतावत् जानन्तु, अत्र स्वरनिमित्तम् अनन्तरं कालान्तरे अवगमनं भवति। स्वरनिमित्तम् अयं विषयः अत्र एवं, अन्यथा रूपे तु कोऽपि भेदः नास्ति। कारणं तत्र अनुबन्धलोपे तु एवमेव भवति, तत्र प्राङ्मुखी इत्येव भवति। तस्मात् एवमेव प्राङ्मुखी इति भवन्तः मया उक्तसूत्राणि एकवारं भवन्तः द्रष्टुं शक्नुवन्ति, यदि कुत्र यदा स्वरप्रक्रियायां भवतामस्ति सिद्धान्तकौमुदी अस्ति, अन्यथा एतत् मध्येपि द्रष्टुं शक्यते। द्वित्रिसूत्राणि मया उक्तानि। अनुदात्तौ सुप्पितौ, बहुव्रीहौ प्रकृत्या पूर्वपदम्, तदनन्तरं पुनः निपाताः आद्युदात्ताः, बहुव्रीहौ प्रकृत्या पूर्वपदम्। एतानि सूत्राणि एकवारं भवन्तः द्रष्टुं शक्नुवन्ति। अग्रे गच्छामः। तर्हि प्राङ्मुखी इति भवति, प्राङ्मुखी इति तत्र रूपं भवति। तावदेव अस्ति। इदानीं तस्य प्रक्रियायाः आवश्यकता नास्ति। प्राङ्मुख इ यस्यति च इति अकारलोपः, प्राङ्मुख इ प्राङ्मुखी इति तत्र एव भवति। तेन प्राङ्मुखी इति भवति आद्युदात्तं पदं। तर्हि एतस्य आद्युदात्तत्वम् अस्ति। आद्युदात्तत्वम्, आद्युदात्तं पदम् इति तत्र दत्तमस्ति। आद्युदात्तं पदम् इति तत्र दत्तमस्ति। Right?
इदानीं मम मम अग्रिम कश्चन इदानीं 7:30 एकत्र मम कार्यक्रमः अस्ति। तत्र तेन कारणेन अहम् इदानीं 5 निमेषात् पूर्वम् अद्य मम वर्गं समापयामि। वाहः इति सूत्रं वयं श्वः अग्रिमे वर्गे वयं पश्यामः। 7:30 कस्यचित् शिबिरस्य उद्घाटनकार्यक्रमः अस्ति, तत्र मया भवितव्यमस्ति। अस्तु न, वयम् अत्र शान्तिमन्त्रेण कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।